अन्नदाता सुखी भव अन्नदाता सुखी भव देवराज्यसेव्यमानपावनाङ्ग्रिपङ्कजं व्यालयज्ञसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्ति तं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे भानुकोटिबास्परं भवाद्वितारकम्परं नीलकण्ठमीचिता ददायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालवैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियम् काशिकापुरादिनाथ कालभैरवंभजे मुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनन्मनोज्ञहेमकिङ्किनीलसड्घटिं काशिकापुरादिनाथ कालभैरवंभजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभ ङ्गमण्डलं काशिकापुरादिनाथ रत्नपादुका रत्नपादुकाप्रभाभिरामपादयुक्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्टमोक्षनं काशिकापुरादिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोषसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदा नायकं कपालमालिकादरं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पत्